कृपया एकां कथां शृण्वन्तु। प्रश्नः अस्ति, कः पुरुषः किं गुणं दर्शयति? एकदा कोऽपि धनिकः वने गच्छति स्म। अकस्मात् त्रयः चोराः आक्रमणम् अकुर्वन्। धनिकस्य सर्वं धनम् अगृह्णन् च। तदा प्रथमः चोरः अवदत्, धनिकः हन्तव्यः, अहं धनिकं मारयामि। तदा द्वितीयः चोरः अवदत्, किमर्थं मारयसि? वयं सर्वदा धनम् इच्छामः, वयं धनं प्राप्तवन्तः, अतः हत्या न आवश्यका। अहं धनिकं वृक्षेण सह बध्नामि। इति उक्त्वा द्वितीयः चोरः धनिकं वृक्षेण सह अबध्नत्। तदनन्तरं त्रयः चोराः अगच्छन्। कश्चित् समयानन्तरं तृतीयः चोरः आगतवान्। सः धनिकं मुक्तः कृतवान्। सः धनिकम् अवदत्, अहं भवतः कष्टं जानामि, किन्तु भवान् मुक्तः अस्ति। भवान् स्वगृहं गच्छतु। अहं भवन्तं सुरक्षितं मार्गं दर्शयामि। तेन मार्गेण भवान् शीघ्रेण अपि स्वगृहं गन्तुं शक्नोति। इति उक्त्वा तृतीयः चोरः सुरक्षितं मार्गम् अदर्शयत्। धनिकः अवदत्, भवान् मां मुक्तः कृतवान्, मम साहाय्यम् अपि कृतवान्। मया सह आगच्छतु। मम परिवारजनाः भवतः स्वागतम् एव करिष्यन्ति। तदा तृतीयः चोरः अवदत्, तत्र गन्तुं मम कृते अशक्यः अस्ति। मया विना एव भवान् गच्छतु अग्रे। इति उक्त्वा तृतीयः चोरः अपि प्रयाणम् अकुर्वत्। कथा समाप्ता। कः बोधः प्राप्नुमः वयम्? वनं दर्शयति एतद् विश्वम्। प्रथमः चोरः दर्शयति तमोगुणम्। अतः तमोगुणः अस्मान् मारयति, विध्वंसं करोति च। द्वितीयः चोरः दर्शयति रजोगुणम्। अतः रजोगुणः बध्नाति मानवान्। रजोगुणः इत्युक्ते इच्छाः। रजोगुणः कर्मसङ्गेन निबध्नाति। तृतीयः चोरः दर्शयति सत्वम्। सत्वम् एव दर्शयति मार्गं प्रति ईश्वरम्। सत्वगुणः इत्युक्ते दया, क्षमा, प्रज्ञा, भक्तिः च। धनिकः दर्शयति मानवम्। मानवस्य वास्तविकं स्वरूपमस्ति परब्रह्मन्, सत् चित् आनन्दस्वरूपम्। यदा मानवः त्रीन् गुणान् अतिवर्तते, गुणातीतः भवति च, तदा सः परब्रह्म भूयाय योग्यः भवति। नमो नमः, धन्यवादाः। मम नाम पूर्णिमा सम्भूस्। अहं पुणे नगरे निवसामि।